शिवं ब्रह्मांड व्याप्त देह भसित हि मरुचा भासमाना भुजंगैः कंठे कालाः कपर्दाः कलित शशिकलाश्चण्डकोदण्डहस्ताः त्रियक्ष्या रुद्राक्षभूषाः प्रणत भयहराः शाम्भवा मूर्तिभेदाः रुद्रा श्री रुद्रसूक्त प्रकटिता विभवानः प्रयच्छन्तु सौख्यम्। श्री अलमेलुमंगा पद्मावती समेत श्री वेंकटेश्वर स्वामिने नमः। श्रियः कांताय कल्याण निधये निधयेऽर्थिनां श्री वेंकटनिवासाय श्रीनिवासाय मंगलम्। श्री सूर्यनारायणाय नमः। जपा कुसुम संकाशं काश्यपेयं महाद्युतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। श्री सूर्यनारायणाय नमः। तदंग श्री सीतारामचंद्र स्वामिने नमः। रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्री सीतारामचंद्र स्वामिने नमः। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। श्री सीतारामचंद्र स्वामिने नमः। ध्यायामि ध्यानं समर्पयामि। श्री पीठस्थितावाहितेभ्यः सर्वेभ्यो देवताभ्यो नमः। आवाहयामि ध्यानं समर्पयामि। पादयोः पाद्यं या ते रुद्र शिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः या विशुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहिगुं श्रेयः पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषत् अहिगुश्च सर्वाञ्जं धयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणभुत बभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशोभैषागुं हेडकीमहे असौ यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोहन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्यां याश्च ते हस्तैषवः पराता भगवो वप अभतत्य धनुस्त्वं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यन् धनुः कपर्दिनो विशल्यो बाणवागुं पुत अनेशन्नस्येष व आहुरस्य निषङ्गधिः या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् गृणक्तो विश्वतः अथो यदिशुधिस्तवारे अस्मन्निधिहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाङ्कपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमदेवतीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे
स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाविभ्यो जिघागुंसद्भ्यो उष्णतां पतये नमो नमो सिमध्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमध्यो धन्वाभ्यश्च वो नमो नमः आतन्वा नेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसुजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रुगुंहतेभ्यश्च वो नमो नमो गुत्सेभ्यो गुत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संगृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुष्टमाय च सुमते च नमो खरस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे च धिराय च नमः शीघ्र्याय च शीघ्राय च नमः ऊर्ण्याय च वस्मन्याय च नमः स्रोतस्याय च द्वेप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वनियाय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च शुरधाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो धुम्धुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वृष्याय च वृष्ट्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च यस्तराय च नमः शिवाय च शिवतराय च नमः शिवेभ्याय च पूज्याय च नमः पाद्याय च भाग्याय च नमः प्रतरणाय दोत्तरणाय च नमः आताद्याय च लाद्याय च नमः शक्याय च हेम्याय च नमः स्थितत्याय च प्रभात्याय च नमः इरिण्याय च प्रबद्धाय च नमः पिबंशिलाय च क्षयणाय च
नमः कपद्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्ध्याय च सोर्म्याय च नमः पन्याय च पन्नशद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वह्किरेभ्यो देवानागुं हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्भत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभत्केभ्यः द्रापे अन्धतस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्माधोमो येषां किञ्चनामवतु याते रुद्रशिवा तनु शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्दिने क्षयद्वीराय प्रभरामहे मतिं विधानश्चमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं मृडानो रुद्रोतनो मयस्कुधे क्षयद्वीराय नमसा विधेमते यच्छन्तयोश्चमनुरागे पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुष्मानो घोषमानो अश्वेषुरीरिषः वीरान् मानो रुद्रभावितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघनभूतपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देवभ्रो यथा च नः शर्म यच्छद्विबर्हाः स्तुहि श्रुतं गर्त सदैवानं मृगन्न भीमं वहद्रुमुग्रं मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निभवन्तु सेनाः परिणो रुद्रस्य हेतरवृणक्योपरिद्वेषस्य दुर्मतिरघायोः अवस्थिराभवभ्यस्तनिष्वमेध्वस्तोकाय तनयाय मृडय मेढुष्टमशिवतमशिवो न स्तुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकिरिध विलोकित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयो नमस्पन्दिभवन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकुधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयो जने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवास्तिकण्ठाः सर्वाधाः क्षमाचराः नीलग्रीवास्तिकण्ठादिवगुं रुद्रागुपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखा सक्कवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विपदो जनान् ये पदाम्पधिरक्षय ऐलभृताय विदः ये तीर्थानि प्रचलन्ति सुखावन्तो निषङ्गिणः एतावन्तश्च भूयागुं षष्ठदिशो रुद्राभिजस्थिरे तेषागुं सहस्रयो जनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं पातो वर्षवशवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो वडयन्तु देयन्तु स्मो यश्च नो द्वेष्टितं भोजुम्भे दधामि त्र्यम्बकं यजामहे सुगन्ध्यं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे यमामृतातो यो रुद्रो अग्नो यो अप्सुज ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमगितं पाशा मृत्यो मृत्याय हन्तवे तान् यज्ञस्य मायजा सर्वान् अपगिजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरस्य रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवों सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति मणि मेरो कांचन दत्तानां गवां कोटिशतैरपि पंचकोटि तुरंगाणां तत्फलं शिव दर्शनम्।